मोजिल्ला फायरफॉक्स मध्ये एक्सटेन्शन इति विषयकपाठं प्रति स्वागतम्। अस्मिन् पाठे वयम् एक्सटेन्शन अथवा add-ons तेषाम् इन्स्टाल् करणं तथा recommended extension इति विषयान् पठामः। अत्र वयम् उबुन्तु 10.4 मध्ये फायरफॉक्स 7.0 आवृत्तिम् उपयुञ्जाना स्मः। वयमिदानीं फायरफॉक्स ब्राउजर उद्घाटयामः। डिफॉल्ट् रूपेण याहू होमे पेज उद्घाटितं भवति। एक्सटेन्शन्स् अथवा add-ons इत्युक्ते किम्? एक्सटेन्शन इत्येते फायरफॉक्स ब्राउजर इत्येतस्मिन् नूतनं वैशिष्ट्यं योजयितुम् अवकाशं कल्पयति, तथा च विद्यमानं वैशिष्ट्यं वर्धयितुमपि सहकरोति। अपि च फायरफॉक्स ब्राउजर इत्येतं भवतां चयनानुगुण्येन कस्टमैस् कर्तुं सहकरोति। एते फायरफॉक्स ब्राउजर इत्यस्य अङ्गरूपेण सन्ति, तथा एते ब्राउजर इत्यस्य सामर्थ्यं वर्धयन्ति। उदाहरणार्थं भवन्तः एक्सटेन्शन इत्येतम् इन्स्टाल् करणद्वारा विज्ञापनानि तथा पॉप-अप् इत्येतानि प्रतिबद्धुं शक्नुवन्ति। वस्तूनां मौल्यं तोलयितुमपि शक्नुवन्ति। वायुमण्डलस्य अपडेट् अपि योजयितुं शक्नुवन्ति। वयमिदानीं ग्राब एण्ड ड्रैग इति कञ्चन एक्सटेन्शन् संस्थापयामः। ग्राब एण्ड ड्रैग इत्येतत् जालपुटम् अनेकरीत्या स्क्रोल् कर्तुं सहकरोति। इदम् अडोबे एक्रोबैट् इत्यस्य ग्राब एण्ड ड्रैग इति वैशिष्ट्यवदेव भासते। मेन्यू बार् मध्ये टूल्स् उपरि नुत्वा add-ons इत्यस्य उपरि नुदन्तु। add-ons मैनेजर टैब उद्घाट्यते। पर्यायेण भवन्तः Ctrl+Shift+A इति कीलान् एकदैव नोदयित्वा add-ons मैनेजर टैब उद्घाटयितुं शक्नुवन्ति। add-ons मैनेजर इत्यस्य वामफलके विद्यमानानि चयनानि दृग्गोचराणि भवन्ति। गेत् add-ons इति चयनस्य डिफॉल्ट् रूपेण चयनं तावत् अवलोकयन्तु। वामफलके यत् चयनं चितं तद्विषयकविचाराः दक्षिणफलके दृग्गोचराः भवन्ति। तस्मात् दक्षिणफलकम् add-ons इत्येतान् विवृणोति तथा तेषाम् उपयोगविचारान् अपि ज्ञापयति। तेन समम् अस्माभिः इन्स्टाल् कर्तुं यानि योग्यानि add-ons सन्ति तेषां सूचीमपि ददाति। वयमिदानीं ग्राब एण्ड ड्रैग इति नूतनं add-on एकम् इन्स्टाल् कुर्मः। आदौ उपरि दक्षिणपार्श्वस्थे सर्च बार मध्ये ग्राब एण्ड ड्रैग इति टङ्कयित्वा Enter नुदन्तु। दक्षिणफलके अस्माभिः अन्विष्टेन नाम्ना सह साम्यं यद् भजते तादृशम् add-on इत्येतेषां सूची दृश्यते। तथा सर्वाणि add-on इत्येतानि तेषां नाम्नां पुरस्तात् ड्रैग इति पदेन युक्ताः भवन्ति इति अवलोकयन्तु। तथैव यत् समीचीनं साम्यं भजते ग्राब एण्ड ड्रैग इति तत् पट्टिकायाः प्रथमचयत्वेन गोचरं भवति। इन्स्टाल् उपरि नुदन्तु। सामान्यतः अधिकतन्त्रांशेषु यथा एण्ड यूजर लाइसेन्स अग्रीमेंट्स् इति भवति, एवमेव कानिचन add-on मध्ये अपि इदं द्रष्टुं शक्यते। एण्ड यूजर लाइसेन्स अग्रीमेंट इति संवादपेटिकायाम् एक्सेप्ट एण्ड इंस्टॉल इत्यत्र नुदन्तु। add-on डाउनलोडिंग प्रोग्रेस् बार इत्येतत् दृश्यते। अनन्तरं when you restart Mozilla Firefox, the add-on will be installed इति सन्देशः दृश्यते। Restart now इत्यत्र नुदन्तु। फायरफॉक्स ब्राउजर पिधाय पुनरुद्घाटितं भवति। add-ons मैनेजर नूतनं टैब मध्ये उद्घाट्यते। पश्यन्तु, दक्षिणफलके एक्सटेन्शन टैब मध्ये ग्राब एण्ड ड्रैग इति एक्सटेन्शन दृश्यते। पूर्वोक्तविधानानुसारेण स्क्रैप बुक इति अन्यदेकम् एक्सटेन्शन संस्थापयामः। स्क्रैप बुक जालपुटानां सङ्ग्रहं रक्षितुं व्यवस्थापितुं च साहाय्यं करोति। इन्स्टालेशन् इत्यस्य प्रोग्रेस् बार तथा फायरफॉक्स इत्यस्य पिधानानन्तरम् उद्घाटनं करणीयम् इति सन्देशः इत्येतद्वयमपि भिन्नतया न गोचरीभवति इत्येतत् अवलोकयन्तु। ते स्क्रैप बुक इति बार मध्ये एव गोचराः भवन्ति। रिस्टार्ट् नौ इत्यत्र नुदन्तु। स्क्रैप बुक फायरफॉक्स मध्ये इन्स्टाल् कृतं भवति। पाठं सद्यः स्थगयित्वा इमम् अभ्यासं कुर्मः। फायरफॉक्स ब्राउजर मध्ये add-ons मैनेजर इत्येतत् उद्घाटयामः। गेत् add-ons इति ऑप्शन मध्ये फीचर्ड add-ons इति पट्टिकायां नूतनं add-ons एकम् इन्स्टाल् कुर्वन्तु। add-ons मैनेजर मध्ये एक्सटेन्शन विकल्पस्य उपयोगद्वारा add, delete अथवा update इति एक्सटेन्शन इत्यस्य नियन्त्रणं कुर्वन्तु। फायरफॉक्स ब्राउजर मध्ये add-ons मैनेजर टैब उपरि नुदन्तु। वामफलके एक्सटेन्शन उपरि नुदन्तु। दक्षिणफलकं भवतां सङ्गणके एतावता एव संस्थापितं एक्सटेन्शन इत्येतान् दर्शयति। स्क्रैप बुक विषये अधिकं ज्ञातुं तं सेलेक्ट् कृत्वा मोरे इत्यस्य उपरि नुदन्तु। स्क्रैप बुक विषयकविचाराः दृश्यन्ते। अस्य एक्सटेन्शन इत्यस्य विषये ज्ञातुं वेबसाइट लिंक उपरि नुदन्तु। इदानीं वामफलके एक्सटेन्शन ऑप्शन इत्यस्य उपरि नुदन्तु। प्रत्येकस्यापि एक्सटेन्शन इत्यस्य डिसेबल अथवा रिमूव इति प्रेफरेन्स् युक्ततया भवनं पश्यन्तु। ग्राब एण्ड ड्रैग इत्येतं चित्वा प्रेफरेन्स् इत्यस्य उपरि नुदन्तु। भवन्तः भवताम् इच्छानुसारम् अस्याः संवादपेटिकायाः उपयोगद्वारा योजयितुं शक्नुवन्ति।
संवादपेटिकातः बहिरागन्तुं कैन्सेल उपरि नुदन्तु। इदानीं स्क्रैप बुक इत्येतत् चित्वा प्रेफरेन्स उपरि नुदन्तु। स्क्रैप बुक ऑप्शन्स् इति संवादपेटिका ग्राब एंड ड्रैग प्रेफरेन्सेस् इति संवादपेटिकातः भिन्नं वर्तते इति अंशम् अवलोकयन्तु। एवं प्रत्येकमपि तस्यैव वैशिष्ट्य सेट्टिंग ऑप्शन तः युक्तं भवति। यदि क्वचित् एक्सटेन्शन मध्ये प्रेफरेन्स इति कुड्मं न दृश्यते तर्हि तस्य कृते प्रेफरेन्स इत्येते न भवन्ति इति सूचितं भवति। स्क्रैप बुक ऑप्शन तः बहिरागन्तुं क्लोज़ इत्यत्र नुदन्तु। भिन्न तन्त्रांशवत् add-ons मध्ये अपि नियमेन अपडेट इत्येतत् द्रष्टुं शक्यते। स्क्रैप बुक इत्येतम् अपडेट कर्तुं तं चिन्वन्तु, अनन्तरं तस्योपरि दक्षिणनोदनं कृत्वा फाइंड अपडेट्स् इत्येतं चिन्वन्तु। अपडेट इत्येते यदि उपलभ्यन्ते तर्हि अपडेट इति कुड्मं दृश्यते। add-on इत्येतान् अपडेट कर्तुं तस्य उपरि नुदन्तु। स्क्रैप बुक मध्ये अपडेट इत्येतत् नोपलभ्यते इत्यतः अपडेट इति कुड्मं न भवति। यदि भवन्तः एक्सटेन्शन् इत्येतान् उपयोक्तुं न इच्छन्ति तर्हि डिसेबल इत्यत्र नुदन्तु। भवतां सङ्गणकतः एक्सटेन्शन् इत्येतान् निष्कासितुं रिमूव कुड्मं नुदन्तु। वयमिदानीम् एक्सटेन्शन् विषये अधीतवन्तः। अतः वयमिदानीं फायरफॉक्स इत्यस्य अत्युत्तमरीत्या उपयोगार्थं विविधवैशिष्ट्ययुक्तम् एक्सटेन्शन् इत्येतम् उपयोक्तुं शक्नुमः। नानाविधस्य add-on इत्यस्य विषये ज्ञातुं गेत् add-ons इति चयनम् उपयोक्तुं शक्यते। अनन्तरं भवद्भ्यः यत् अतीवावश्यकं तथा उपयोगकारी add-on इति भवति तादृशं चित्वा इन्स्टाल् कर्तुमपि शक्नुवन्ति। फायरफॉक्स एक्सटेन्शन् विषये अधिकज्ञानार्थं फायरफॉक्स जालपुटं प्रति गच्छन्तु। अधुना पाठस्यास्य अन्तिमघट्टे स्मः। अस्मिन् पाठे वयम् एक्सटेन्शन्, तेषां संस्थापनं तथा रिकमेण्डेड एक्सटेन्शन् इत्येषां विषये अधीतवन्तः। अत्र भवद्भ्यः अभ्यासः वर्तते। वेबमेल नोटिफायर इति नामयुक्तम् एक्सटेन्शन् एकम् अन्विषन्तु, तथा तं भवतां सङ्गणके संस्थापयन्तु। अस्य एक्सटेन्शन् इत्यस्य फीचर्स् तथा तेषाम् उपयोगद्वारा भवतां मेल अकाउंट इत्यस्य अपठितं मेल परिशीलितुं ज्ञास्यन्तु। एक्सटेन्शन् इत्येतं निष्क्रियं कुर्वन्तु। तं फायरफॉक्स इत्यस्मात् निवारयन्तु। अधो निर्दिष्ट लिंक मध्ये विद्यमानं चलच्चित्रं पश्यन्तु। इदं स्पोकेन ट्यूटोरियल इत्यस्य सारांशं वदति। भवतां समीपे उत्तमं बैंडविड्थ यदि नास्ति तर्हि इदम् अवचिन्वन्तु। इमं पाठमाधारीकृत्य स्पोकेन ट्यूटोरियल गणः कार्यशालां प्रचालयति। ऑनलाइन परीक्षायां ये उत्तीर्णाः भवन्ति तेभ्यः प्रमाणपत्रमपि दीयते। अधिकज्ञानार्थं contact@spoken-tutorial.org इति अन्तर्जालद्वारा सम्पर्कं कुर्वन्तु। अयं पाठः टाक् टु ए टीचर इति परियोजनायाः भागः वर्तते। इमं प्रकल्पं राष्ट्रियसाक्षरता मिशन ICT MHRD भारतसर्वकारः इति संस्था समर्थयति। अस्य विषये अधिकज्ञानार्थम् अधो विद्यमानं लिंक पश्यन्तु। http:/spoken-tutorial.org/nmeict-intro। अस्य पाठस्य अनुवादकः प्रवाचकश्च बेंगलूरुतः शशाङ्कः त्वार। सहयोगाय धन्यवादाः।